देवीनारायणीयम् दशकम् 20 देवकी पुत्रवधम्। अतोरुपुण्ये मथुरापुरे तु विभूषिते मौक्तिकमालिकाभिः श्रीदेवकी शौरिविवाहरङ्गे सर्वैः श्रुतम् व्योमवच स्फुटार्तम्। अवेहि भो देवकनन्दनायाः सुतोष्टमः कंस तवान्तकः स्यात् श्रुत्वेति ताम् हन्तुमसिम् ददानः कंसो निरुद्धो वसुदेवमुख्यैः। अताह शौरी शृणु कंसपुत्रान् ददामि ते शपथम् करोमि एतद्वचो मे व्यभिचर्यते चेन् मत्पूर्वजाता नरके पतन्तु। श्रद्धाय शौरेर्वचनम् प्रशान्तः ताम् देवकीम् भोजपतिर्मुमोच। सर्वे च तुष्टा यदवो नगर्याम् तौ दम्पती चोषतुरात्तमोदम्। काले सती पुत्रमसूततातः कंसाय निःशङ्कमदात्सुतम् स्वम् हन्तानमेयम् शिशुरित्युदीर्य तम् प्रत्यदाद्भोजपतिश्च तस्मै। अथाशुभूभार विनाशनाख्य त्वन्नाटकप्रेक्षणकौतुकेन श्रीनारदः सर्वविदित्य कंस अदृश्यहासं सकलम् जगाद। त्वम् भूपदैत्य खलु कालनेमिर्जगत्प्रसिद्धो हरिणा हतश्च तत्रोऽत्र जातोऽसि सुराहरिश्च त्वाम् हन्तुमिच्छन्त्यधुनापि शत्रुम्। देवास्तदर्थम् नररूपिणोऽत्र व्रजे च जाता वसुदेवमुख्याः नन्दादयश्च 13 इमेन विस्रम्भणीया न च बान्धवास्ते। त्वम् व्योमवाणीम् स्मर देवकस्य पुत्र्या सुतेष्वष्टमताम् गतः सन् स त्वाम् निहन्ता हरिरेव शत्रुर्अल्पोऽपि नोपेक्ष्य इतीर्यते हि। सर्वात्मजानाम् नृपमेलने स्याः सर्वेष्टमास्यु प्रथमे च सर्वे मायाविनम् विद्धि हरिम् सदेति गते मुनौ क्रोधमियाय कंसः। स देवकी सूनुमरम् जगान कारागृहे ताम् पतिमप्यबध्नात् तयोः सुतान् 6 खलु जातमात्रान् हत्वा कृतम् स्वम् हितमेव मेने। कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापम् करवाणि देवी ममास्तु सत्कर्म रतिप्रियस्ते भवानि भक्तम् कुरु माम् नमस्ते। श्रीमात्रे नमः।